नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अत्यन्तं दुरन्ता एका वार्ता एव भवतः पुरतः वदामि। त्रिशूर् नगरे एप्रिल् मासस्य 26 दिने सम्पत्स्यमाने पूरोत्सवस्य शोभप्रभां विनष्टन् मुण्डत्तिकोड् देशे स्फोटननिर्माणशालायां सञ्जाते विस्फोटने 14 जनाः हताः 12 जनाः गुरुतरेण रुग्णाश्च भवन्ति। रुग्णेषु येषु च 70% अग्निना प्रहारिताश्च। पूर्वस्मिन् दिने सायङ्काले 3.5 समये आरब्धा विस्फोटनपरम्परा 2 घण्टा समयं यावत् अनुस्यूततया अवर्तन्त। दुरन्तपश्चात्तले तृशूर् पूरम् आर्भाडं विना एव प्रचालयितुं पारम्यक्काव् तिरुवम्बाडी देवसङ्घौ निश्चिक्यदुः। एतदर्थं सर्वकारस्य निर्णयं प्रतीक्षमाणः एव तौ अवर्तेताम्। प्रधानमन्त्री मृतानां परिवारेभ्यः 2 लक्षं रूप्यकाणि, रुग्धानां कृते 50,000 रूप्यकाणि च सहायवाग्दानं कृतवान् अस्ति। मृगप्रेमिणां कृते एका शुभवार्ता अत्र अहं वदामि। गजानां गवां च परिपालन संरक्षणार्थं गुरुवायूर् देवस्य अधीने वर्तमाने पुन्नत्तूर् कोट्ट इति गजसङ्केते आधुनिकसौकर्ययुक्तः आतुरालयः स्थापयितुं रिलयन्स् सङ्घेन वाग्दत्तम् अस्ति। एतदर्थं रिलयन्स् सङ्घस्य आगोल मृगसंरक्षणकेन्द्रस्य वन्तारा इति सङ्घमेधाविनः पुन्नत्तूर् केन्द्रस्य गजपरिपालनकेन्द्रं समदर्शयन् च। अतीतदिने वन्तारा मृगसङ्केतसङ्घस्वामी श्री अनन्त् अम्बानी महोदयस्य गुरुवायूर् देवालय सङ्केतसन्दर्शने समये एव ईदृशः निर्णयः करोति स्म। गुरुवायूर् देवालयात् 2 किलोमीटर् दैर्घ्ययुक्तं पुन्नत्तूर् गजसङ्केतं केरळराज्ये बृहत्तमगजपरिपालनकेन्द्रं भवति। धन्यवादः।